एको विष्णुर्महद्भूतम् एको विष्णुर्महद्भूतम् एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः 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 त्रीन् लोकान् व्याप्य भूतात्मा त्रीन् लोकान् व्याप्य भूतात्मा त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः भुङ्क्ते विश्वभुगव्ययः भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो इमं स्तवं भगवतो इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् विष्णोर्व्यासेन कीर्तितम् विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः पठेद्य इच्छेत् पुरुषः पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च श्रेयः प्राप्तुं सुखानि च श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवम् विश्वेश्वरमजम् देवम् विश्वेश्वरमजम् देवम् जगतः प्रभुमव्ययम् जगतः प्रभुमव्ययम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् भजन्ति ये पुष्कराक्षम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति न ते यान्ति पराभवम् ॐ नम इति न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच पद्मपत्रविशालाक्ष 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 पद्मनाभसुरोत्तम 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 भक्तानामनुरक्तानाम् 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 त्राता भवजनार्दन राधा भवजनार्दन राधा भवजनार्दन श्रीभगवानुवाच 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 यो मां नाम सहस्रेण यो मां नाम सहस्रेण यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव स्तोतुमिच्छति पाण्डव स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सोऽहमेकेन श्लोकेन सोऽहमेकेन श्लोकेन स्तुत एव न संशयः सुत एव न संशयः सुत एव न संशयः स्तुत एव न संशय ॐ नम इति सुत एव न संशय ॐ नम इति सुत एव न संशय ॐ नम इति व्यास उवाच व्यास उवाच व्यास उवाच वासनात् वासुदेवस्य वासनात् वासुदेवस्य वासनात् वासुदेवस्य वासितं भुवनत्रयम् वासितं भुवनत्रयम् वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि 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 वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तुत ॐ नम इति वासुदेव नमोऽस्तुत ॐ नम इति वासुदेव नमोऽस्तुत ॐ नम इति